um, third chapter of Bhagavad Gita, Karma Yoga, the yoga of action. Arjuna Uvacha Jayasi Chet Karmanaste Mada Buddhirjanardana Tatkim Karmani Gore Mam Nyojasi Kesava व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसि वामे तत्तेऽहं वद निश्चित्य येन श्रेयोऽहम् अप्नुयम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरप्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। न कर्मणाम् अनरम्भन् नैष्कर्म्यां पुरुषोऽश्नुते न क संन्यासनद्येव सिद्धिं सम्मधिगच्छति। न हि कश्चित् क्षणम् अपि चादौ तिष्ठति अकर्मकृत् कर्यते अवश्य कर्म सर्वा प्रकृतिर्गुणैः। कर्मेन्द्रियाणि संयम्य अस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते। यस्तु इन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मेन्द्रियै कर्मयोगम् अशक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो हि अकर्मणा शरीरायात्रापि कातेन प्रसिद्ध्येत् अकर्मणा। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गः समाचारः। सः यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषावोऽस्त्व इष्टकामादुक् देवन् भवयतानेन ते देवा भवयन्तु वा परस्परं भवयन्तः श्रेया परम् अवाप्स्यथ। इस्तन्वोऽहं हि वो देवा दश्यन्ति यज्ञभाविता तैर्दत्तन् अप्रदयैवो यो भुङ्क्ते स्तेन एवाशा। यज्ञासिस्तसिना सान्तो मुच्यन्ति सर्वकिल्बिषा भुञ्जते ते अगं पपये पचन्ति आत्मकरणात्। अन्नात् भवन्ति भूतानि पर्जन्यत् अन्नसम्भवात् यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्मसारासमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्।
एवं प्रवर्तितं चक्रं ननुवर्तयति हाया अगह्युरिन्द्रियरामो मोघं पार्थ सा जीवति यस्त्वत्मा रतिर्येव स्यादात्मा तृप्तस्कमनवा आत्मानि एव का सन्तुष्टस्तस्य कार्यं न विद्यति नैव तस्या कृतेनार्थो न कृतेन कश्चन नाकस्य सर्वभूतेषु कश्चित् अर्थव्यापश्रया तस्माद् अशक्ता सततं कार्यं कर्मशमकारा अशक्तो ह्यकरं कर्म परमप्नोति पुरुषः कर्मणैव हि संसिद्धिम् अशिता जनकादया लोकसंग्रहम् एवापि सम्पश्यन् कर्तुम् अर्हसि यद्यद् अकर्ति श्रेष्ठस्तत् तदेवतारो जनः स यत्प्रमाणं कुरुते लोकस्तत् अनुवर्तति नामे प्रतस्ति कर्तव्यं त्रिषु लोकेषु किंकन ननवाप्तम् अवक्तव्यं वर्तयेवा कर्मणि यदि ह्यहं न वार्तेयं जातु कर्मणि अदन्त्रिता मम वार्तमनुवर्तन्ते मनुष्या पार्थ सर्वशः उच्छिदेयुरिमे लोका न कुर्यं कर्म चेदहं शङ्करस्य का कर्ता शम् उपहन्यम् इमा प्रजा शाक्तकर्माणि अविद्वांसो यत कुर्वन्ति भारत कुर्यात् विद्वांस ततशक्ताः चिकीर्षुर्लोकसंग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनं जोषयेत् सर्वकर्माणि विद्वान् युक्ता समकारन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकारा विमुक्तात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागायो गुणागुणेषु वर्तन्त इति मत्वा न संचते प्रकृतिर्गुणसमुद्धा सज्जन्ति गुणकर्मासु तन्न कृत्स्नाविदो मन्दन् कृत्स्नाविन्ना विचल्यते मयि सर्वाणि कर्माणि संयस्यध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगताज्वारा ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धवन्तो नश्यन्तो मुच्यन्ति तेऽपि कर्मभिः ये त्वेतदभययिष्यन्तो ननुतिष्ठन्ति मे मदं सर्वज्ञानविमुतं स्तन् विद्धि नास्तन् अचेतसा सदृशं शेषस्ते स्वस्या प्रकृतिर्ज्ञानवानपि प्रकृतिं यन्ति भूतानि निग्रहाः किं करिष्यति इन्द्रियस्येन्द्रियस्यर्थे रागद्वेषो व्यवसस्तदु तयोर्न वशम् अगच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयन् स्वधर्मो विगुणा परधर्मस्वनुष्ठितात् स्वधर्मे निधनं श्रेया
परधर्मो भयावहा। अर्जुन उवाच अत केन प्रयुक्तो यं पापं शरदि पुरुषा अनिच्छन् अपि वर्ष्णेय बालद् इव नियोजिता। श्रीभगवानुवाच काम ईश क्रोध ईश रजो गुणसमुद्भवा महाशानो महापाप्मा विद्धि एनम् इह वैरिणम्। धूमेन व्रियते वह्निर्यदा दर्शो मलेनका यतोल्बेन वृतो गर्भस्तदा तेनदम् अवृतम्। अवृतं ज्ञानम् एतेन ज्ञानिनो नित्यवरिणा कामरूपेण कौन्तेय दुष्पुरेणालेनका। इन्द्रियाणि मनोबुद्धिरस्य अधिष्ठानम् उच्यते एतैर्विमोहयति ईशा ज्ञानम् आवृत्य देहिनाम्। तस्मात्त्वम् इन्द्रियाणि अदौ न्याय्य भारतर्षभ पप्मणम् प्रजाहीहे एनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि परनीयाहुरिन्द्रियेभ्यः परं मनः मानसस्तु परा बुद्धिर्यो बुद्धिपरतस्तुषा। एवं बुद्धे परं बुद्ध्वा संस्तभ्यत्मम् आत्मानं जाहि शत्रुं महाबाहो कामरूपं दुरुषदम्। The Essence, Chapter 3, entitled Karma Yoga of the Bhagavad Gita, the Essence of Upanishads. Thank you.